उवाच प्रणम्य शिरसा देवम् गौरीपुत्रं विनायकम् भक्तावासं स्मरिन् नित्यम् आयुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः निजमिन्द्रभयं तस्य सर्वसिद्धिकरं प्रभो लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् गणपतिस्तोत्रम् षड्मासैः फलं लभे संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वाय समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणे सङ्कष्टनाशनम् नाम श्रीगणपतिस्तोत्रम् सम्पूर्णम्।